हलन्त्यम, आदिरन्तेन सहेता और पुनः हलन्त्यम। अत्र एकः अन्त्य शब्दः आगतः अस्ति, आदि शब्दः अस्ति, पुनः मध्य शब्दः अस्ति। कश्चित् यदि पृच्छति आदिः नाम किम्, आदिः नाम किम्, कः आदिः भवति? यस्य अन्ते भवति। यथा घट इति शब्दः अस्ति, अथवा अस्य आदिः वर्णः कः अस्ति? घ अस्ति। तस्य अन्ते तु किमपि नास्ति। घ अस्य आदौ अपि किमपि नास्ति, तस्य अन्ते अपि किमपि नास्ति। तस्मात् अन्त्यः वर्णः कः अस्ति? आ। टकारात् परम् आ अस्ति। और न एवं विभागः अस्ति, घ आ ट पुनः आ, सम्मेलने सति घट। मध्यवर्णः अस्ति अकार टकार। तर्हि आदिः कः? तर्हि आदिः इत्यस्य परिभाषा अस्ति यस्मात् पूर्वं नास्ति परम अस्ति अस्ति सः आदिः। यस्मात् पूर्वं नास्ति परम अस्ति सः आदिः। यस्मात् पूर्वं किमपि न भवेत् किंतु परम किमपि भवेत् सः आदिः इत्युच्यते। यथा अत्रैव पश्यन्तु, घ आदि अस्ति, घकारात् पूर्वं किमपि नास्ति किंतु घकारात् परम् आ अस्ति, टा अस्ति, आ अस्ति, तस्मात् घ आदि अस्ति। आ आदि इति वक्तुं न शक्यते, कारणम् अकारात् पूर्वं घ अस्ति। अकारात् पूर्वमपि अस्ति, परमपि अस्ति, तस्मात् अकारः आदि नास्ति। अयमपि आदि नास्ति, कारणम् एतस्मात् पूर्वं त्रयः वर्णाः सन्ति। तर्हि यस्मात् पूर्वं किमपि न भवेत् किंतु परम किमपि भवेत् सः आदिः इत्युच्यते। अतएव अण् इति प्रत्याहारे आदि कः अस्ति? आ अस्ति। कारणम् अकारात् पूर्वं किमपि नास्ति किंतु परम् अणा अस्ति। इक् इति प्रत्याहारे इ आदिः अस्ति, कारणम् इकारात् पूर्वं किमपि नास्ति, इकारात् परम् अस्ति। अन्त्यः कः?
अन्त्यः वदन्तु अन्तः वदन्तु समानमेव अस्ति। अन्त्यः अथ च अन्तः उभयोः अर्थः समानः अस्ति। तस्मात् अन्त्यः कः? तर्हि अन्त्यः यस्मात् पूर्वम् अस्ति परं नास्ति सः अन्त्यः। यस्मात् पूर्वम् अस्ति परं नास्ति सः अन्त्यः। यस्मात् पूर्वं तु किमपि भवेत् परन्तु परं किमपि न भवेत्। यथा घट शब्दस्य यः अकारः अस्ति अन्तिमः, तस्मात् पूर्वं तु त्रयः वर्णाः सन्ति परन्तु परम् एकोपि वर्णः नास्ति, तस्मात् अयम् अन्त्यः अस्ति। अयम् अन्त्यः नास्ति, कारणम् एतस्मात् पूर्वमपि अस्ति परमपि अस्ति। अयमपि अन्त्यः नास्ति, एतस्मात् पूर्वमपि अस्ति परमपि अस्ति। अयमपि अन्त्यः नास्ति, कुतः? एतस्मात् परं त्रयः वर्णाः सन्ति। तो यस्मात् पूर्वं तु अवश्यं किमपि भवेत् किन्तु परं किमपि न भवेत्, सः अन्त्यः इत्युच्यते। ततः परं मध्यः। मध्यः कः भवति? यस्मात् पूर्वमपि अस्ति परमपि अस्ति। यस्मात् पूर्वम् अपि अस्ति परमपि अस्ति। सः मध्यः। यथा एतौ द्वौ मध्यौ स्तः, अस्मात् पूर्वमपि अस्ति परमपि अस्ति, एवमेव टकारात् पूर्वमपि अस्ति परमपि अस्ति। तस्मात् अयम् आदिः अयम् अन्त्यः एतौ द्वौ मध्यौ। तस्मात् कश्चित् पृच्छति अन्त्यः कः? तर्हि वक्तव्यम् आदिः कः? तर्हि इदं वक्तव्यं। मध्यः कः? तर्हि इदं वक्तव्यम्। अधुना उपदेशः कः? उपदेशे अन्त्यं हल् इति स्यात्। उपदेश पदेन केषां ग्रहणं कर्तव्यम्? उपदेशः कः भवति इति प्रश्नः अस्ति। तत्र सारल्येन बोधनाय काचित् कारिका उक्ता अस्ति। धातु सूत्र गणोनादि वाक्यलिंगानुशासनम् आगम प्रत्ययादेशाः उपदेशाः प्रकीर्तिताः इति उक्तमस्ति। अतः धातुः सूत्रं वाक्यं लिंगानुशासनम् आगमः प्रत्ययः आदेशः एते एव उपदेशाः भवन्ति। व्याकरणशास्त्रे उपदेशशब्देन एतेषां ग्रहणं कर्तव्यम्।
इति यथा रूढ़िः प्रयोगः अस्ति रूढ़िः पंकजपदेन पद्मस्य ग्रहणं भवति तथैव उपदेशशब्दस्य एतेषु अर्थेषु रूढ़िः अस्ति व्याकरणे उपदेशशब्देन एतेषां ग्रहणं कर्तव्यं तेषां परिगणनं कारिकया कृतमस्ति सूत्रकारेण तु तथा उपदेशशब्दस्य कापि परिभाषा कृता नास्ति अतः व्याख्याकर्तृभिः एवं उक्तमस्ति किंतु सिद्धान्तकौमुद्यां तु एवं नास्ति सिद्धान्तकौमुदीकारः वदति उपदेशः आद्योच्चारणम् देखिए आपके मूल में पंक्ति होगी हलन्त्यम् इति सूत्रमुद्घाटयन्तु आरंभे पृष्ठ संख्या 7 मूले लिखितमस्ति उपदेशः आद्योच्चारणं लिखितमस्ति न वा नास्ति मूले ऊपर देख ये मूल है ये व्याख्या है उपदेशः आद्योच्चारण लाइन के ऊपर ये आपको ये पूरा मूल इधर जैसे कहिए ये मूल ये व्याख्या है तस्मात् अस्माभिः मूलं पठनीयम् अस्ति भट्टोजी दीक्षितः लिखति उपदेशः आद्योच्चारणम् उपदेशः आद्योच्चारणम् उपदेश शब्दस्यार्थः आद्योच्चारणम् अस्ति इति भट्टोजी दीक्षितः वदति कथम् उपदेश शब्दस्य अयम् अर्थः आगतः तर्हि व्युत्पत्त्या आगतः अस्ति अतः आदौ अस्माभिः अयम् उपदेश शब्दः कथं सिद्ध्यति इति चिन्तनीयम् तर्हि एकः उपसर्गः अस्ति उपसर्गाः के भवन्ति भवद्भिः किञ्चित् पठितं स्यात् धातूनाम् आदौ उपसर्गाणां प्रयोगः भवति यथा भवति अनुभवति गच्छति अनुगच्छति हरति संहरति प्रहरति लिखति विलिखति एवं अयम् उप इति उपसर्गः अस्ति पुनः एकः धातु अस्ति दिशिर् दिशिर् उच्चारणे एवं दिशिर् धातु अस्ति उच्चारणे अर्थे उप इति उपसर्गः अस्ति तस्य च अर्थः अस्ति आद्यः दिशिर् इति धातुः अस्ति तस्य अर्थः अस्ति उच्चारणम् तस्मात् उप दिशिर् इत्यत्र दिस् मात्रम् अवशिष्यते इर् इकार रकारस्य लोपः भवति एवं च उप पूर्वकः
दिस् धातुः अस्ति, अस्मात् धातोः भावे इति सूत्रेण घञ् प्रत्ययः क्रियते। कः प्रत्ययः क्रियते? घञ्। उपदिश घञ्। घञ् इत्यत्र अन्त्यस्य एकारस्य हलन्त्यम् इति सूत्रेण संज्ञा भवति, तस्य लोपः इति सूत्रेण लोपः भवति। घा इत्यस्य एकं सूत्रमस्ति लसक्व तद्धिते तद् आगमिष्यति, तेन संज्ञा लोपः आमात्रम् अवशिष्यते। तेन किं भवति? उपदिश आ। घञ् प्रत्ययस्य आर्धधातुक संज्ञा अस्ति, अतः पुगन्त लघुपधस्य च इति सूत्रेण दिस् इत्यत्र यः इकारः अस्ति तस्य गुणः भवति, तेन उपदेश आ और सम्मेलने सति उपदेश। घञ् प्रत्ययान्त शब्दाः पुल्लिङ्गाः भवन्ति, तस्मात् उपदेश शब्दः अपि घञ् प्रत्ययान्तः अस्ति, अतः अयमपि शब्दः पुल्लिङ्गः भवति, तेन उपदेशः इति प्रयोगः भवति। उपदेशः। अधुना घञ् इत्यस्य अर्थः नास्त्येव, तर्हि उप इत्यस्य कः अर्थः अस्ति? आद्य। दिस् इत्यस्य अर्थः कः अस्ति? उच्चारणम्। एवं च उपदेश इत्यस्य अर्थः कः भविष्यति? आद्योच्चारणम्। उपदेशः आद्योच्चारणम्। ठीक है। उपदेशः आद्योच्चारणम्। एवं च उपदेशे अन्त्यम हल इत स्यात्। किं लिखितमस्ति? उपदेशे अन्त्यम हल इत स्यात्। अधुना उपदेशे इत्यस्य स्थाने वयं वदिष्यामः आद्योच्चारणे। आद्योच्चारणे अन्त्यम हल इत स्यात्। आद्योच्चारणे अन्त्यम हल इत स्यात्। यथा आ इ उण् इदम् आद्योच्चारणम् अस्ति। अस्मिन् आद्योच्चारणे अन्त्यम हल किम् अस्ति? अण। सः इत्संज्ञः भवति। एवमेव रि लृक् इदम् आद्योच्चारणम् अस्ति। अस्मिन् आद्योच्चारणे अन्त्यः हल् कः अस्ति? का। सः इत्संज्ञः भवति। अधुना आद्योच्चारणं किं भवति? इदं चिन्तयन्तु। आद्योच्चारणं नाम प्रथमोच्चारणम्। तर्हि भवन्तः एवं चिन्तयन्तु, आ इ उण् इति सूत्रं यदा भगवता पाणिनिना
व्याकरणे आगतम इदम भगवता पाणिनिना न लिखितम न रचितम भगवतः शिवस्य कृपया प्राप्तम इदम सूत्रम। तर्हि तस्मात् पूर्वं कस्यापि आ इ उण् इति सूत्रमस्ति इति ज्ञानम् आसीत् वा? अथवा एवं चिन्तयतु, भगवतः कृष्णेन गीतायाः उपदेशः कृतः, तेषाम् उपदेशात् प्राक् गीतायाः ज्ञानं गीता अस्माभिः केनापि पठिता आसीत् वा? ततः परम् अस्माभिः पठ्यते। तस्मात् गीता आद्योच्चारणम् अस्ति। यः पदार्थः तस्मात् उच्चारणात् पूर्वं ज्ञातः नैव आसीत् तद् आद्योच्चारणम् इत्युच्यते। महाभारते यदा गीतायाः भगवता कृष्णेन उपदेशः कृतः तस्मात् पूर्वं नैव आसीत्, अतः गीतायाः उच्चारणम् आद्योच्चारणम् अस्ति। भगवतः कृष्णेन आदौ गीतायाः उच्चारणं कृतं। तथैव आ इ उण् इति सूत्रस्य भगवता पाणिनिना प्रथमम् उच्चारणं कृतं। तस्मात् इदं तेषाम् आद्योच्चारणम् अस्ति। एवमेव प्रतिसूत्रं वृद्धिरादैच् अदेङ् गुणः इको गुणवृद्धि न धातु लोपार्ध धातुके यानि सूत्राणि सन्ति तानि किं पूर्वम् आसन् वा? तेषाम् उच्चारणात् परमेव अस्माभिः ज्ञातानि सन्ति अन्येन केनापि। तैः यदा व्याकरणं न लिखितं तदा अस्मिन् व्याकरणे किं किं सूत्रमस्ति किम् अस्ति इति कस्यापि ज्ञानम् आसीत् वा? तेषां रचनायाः परमेव अन्येषां ज्ञानं जातं। तस्मात् प्रतिसूत्रं तेषाम् आद्यमस्ति, अस्माकं कृते तु आद्यमस्ति। तस्मात् यत् पूर्वतः नैव ज्ञातम् आसीत्, अपूर्वं यदस्ति, अपूर्वस्य यद् उच्चारणं भवति तद् आद्योच्चारणं भवति। वयमपि वृद्धिरादैच् इति वदामः, तर्हि अस्माभिः यद् वृद्धिरादैच् यद् उक्तं तत्तु पूर्वं ज्ञातम् अस्ति, ज्ञातस्य उच्चारणम् अस्माभिः क्रियते। किन्तु भगवता पाणिनिना यद् उच्चारणं कृतं तत् आद्योच्चारणम् अस्ति। तस्मात् पूर्वं तेषाम् उच्चारणात् प्राक् वृद्धिरादैच् इति सूत्रं कस्यापि ज्ञातं नासीत्। आ इ उण् ऋ ऋक् ए ओङ् ऐ औ छय वरट् इति सूत्राणां कस्यापि ज्ञानं नैव आसीत्। तस्मात् तेषां यदुच्चारणम् अस्ति अपूर्वं यदुच्चारणम्, अपूर्वस्य यदुच्चारणं भवति तद् आद्योच्चारणम् इति उच्यते। अज्ञातस्य यदुच्चारणं तद् आद्योच्चारणम् उच्यते। अस्माभिः अपि उच्चारणं क्रियते, अस्माभिः कस्य उच्चारणं क्रियते? ज्ञातस्य उच्चारणं क्रियते। वृद्धिरादैच् अस्माभिः ज्ञातम् अस्ति, तस्यैव उच्चारणं क्रियते। किन्तु भगवान् पाणिनिः यदा वृद्धिरादैच् इति उक्तवान् तदानीम् इदं सूत्रम् अज्ञातम् आसीत्। तस्मात् आ इ उण् इदम् अज्ञातस्य उच्चारणम् अस्ति। तदानीं कस्यापि इदं ज्ञातं नैव आसीत्। ऋ लृक् इदम् अज्ञातस्य उच्चारणम् अस्ति। ए ओङ् इदम् अज्ञातस्य उच्चारणम् अस्ति। तर्हि अज्ञातस्य यद् उच्चारणं भवति तदेव आद्योच्चारणम् इत्युच्यते। तस्मात् इदं व्याकरणम् आद्योच्चारणभूतम् अस्ति। व्याकरणे किम् अस्ति? तो व्याकरणे सूत्रम धातुः अस्ति, सूत्रम् अस्ति, वार्तिकम् अस्ति, लिंगानुशासनम् अस्ति, आगमः अस्ति, प्रत्ययः अस्ति, अथ च आदेशः अस्ति। अतएव कारिकायाम् उक्तं यत् एते एव उपदेशाः सन्ति। कारणं व्याकरणस्य यद् उच्चारणम् अस्ति तद् आद्योच्चारणमेव अस्ति।
व्याकरणे किम् अस्ति तर्हि इदमेव अस्ति। धातुः अस्ति, सूत्रमस्ति, वार्तिकमस्ति, लिङ्गानुशासनमस्ति, आगमः अस्ति, प्रत्ययः अस्ति, आदेशः अस्ति। एतद् भिन्नं किमपि व्याकरणं नास्ति। तस्मात् तदेव कारिकायां निष्कर्षरूपेण प्रोक्तमस्ति। ठीक है। तरम आद्योच्चारणम नाम अज्ञातोच्चारणम, अज्ञातोच्चारणम आद्योच्चारणम भवति। अधुना उच्चारणम किम् अस्ति? यथा अस्माभिः किम् उच्यते? आ इ उण् इदम् आद्योच्चारणम् अस्ति, किन्तु आ अयम् इदम् उच्चारणम् अस्ति अथवा वर्णः अस्ति? आ तु वर्णः अस्ति, उच्चारणं तु क्रिया अस्ति। तर्हि आ इ उण् इदं तु आद्योच्चारणं नास्ति। एतेषां वर्णानाम् उच्चारणं कृतमस्ति, उच्चारणं भिन्नम् अस्ति, और यस्य उच्चारणं क्रियते सः भिन्नः भवति। यत् संज्ञा क्रियते णकारस्य, तत्तु उच्चारणं नास्ति, तस्य उच्चारणं क्रियते। अतः आद्योच्चारण पदेन यस्य उच्चारणं क्रियते तस्य गणनं कर्तव्यम्। अतः भवन्तः एवम् अर्थं लिखन्तु। आद्योच्चारण विषयः अन्त्यः हल इति संज्ञः स्यात्। आद्योच्चारण विषयः अन्त्यः हल इति संज्ञः स्यात्। आद्योच्चारण विषयः अन्त्यः हल इति संज्ञः स्यात्। यस्य उच्चारणं क्रियते सः उच्चारणस्य विषयः भवति। यथा मया का इति उच्चारणं कृतं, तर्हि ममोच्चारणस्य विषयः अस्ति का। ख इति उच्चारणं कृतम्, अतः ममोच्चारणस्य विषयः अस्ति ख। यस्य उच्चारणं क्रियते सः उच्चारणस्य विषयः भवति। जैसे भवद्भिः गाम आश्रित प्रबंधा लिखिता, निबंध लिखा गाय के गऊ को लेकर के, तो आपके निबंध का विषय क्या है? गऊ। यस्य विषय लिख्यते सः लेखनस्य विषयः भवति। तथैव यस्य उच्चारणं क्रियते सः उच्चारणस्य विषयः भवति। तर्हि आद्योच्चारणस्य यः विषयः अस्ति, आद्योच्चारणस्य विषयः यः अन्त्यः हल भवति सः इत्संज्ञः भवति। यथा आ इ उण् इति सूत्रस्य उच्चारणं कृतं, तर्हि आकारस्य उच्चारणं कृतं, इकारस्य उच्चारणं कृतं, उकारस्य उच्चारणं कृतं, णकारस्य उच्चारणं कृतं। तर्हि आद्योच्चारणस्य विषयः कः अस्ति? आ इ उ ण। आद्योच्चारणस्य विषयः सर्वे अपि वर्णाः सन्ति, तेषु अन्त्यः हल कः अस्ति? तो आद्योच्चारण विषयः यः अन्त्यः हल अस्ति सः इत्संज्ञः भवति। यथा आ इ उण् इत्यत्र आद्योच्चारण विषयः अन्त्यः हल अस्ति ण, सः इत्संज्ञः भवति। रि लृक्
इत्यत्र आद्योच्चारण विषयः अन्त्यः हल्कः अस्ति का सः इत्संज्ञा भवति। ऐ औं ए ओं इत्यत्र आद्योच्चारण विषयः अन्त्यः हल् अस्ति ङ सः इत्संज्ञा भवति। ऐ औच् इत्यत्र आद्योच्चारण विषयः अन्त्यः हल् अस्ति चकारः सः इत्संज्ञा भवति एवं वक्तव्यम्। नहीं तो आप बोलेंगे आद्योच्चारणे अन्त्यम हल इत स्यात्, तो वो आपको कह लेगा कि उच्चारणम तो क्रिया अस्ति, क्रियायाः इत्संज्ञां तो भवान् न करोति, भवान् तो वर्णस्य इत्संज्ञां करोति। तस्मात् अयम् अर्थः वक्तव्यः। आद्योच्चारण विषयः यः अन्त्यः हल् सः इत्संज्ञः भवति। वर्णः उच्चारणस्य विषयः भवति। वयं वर्णानाम् उच्चारणं कुर्मः, तस्मात् उच्चारणस्य विषयः कः भवति? वर्णः भवति। वर्णानाम् एव उच्चारणं क्रियते न वा अस्माभिः? तर्हि यस्य उच्चारणं क्रियते सः उच्चारणस्य विषयः भवति। तर्हि अस्माभिः केषाम् उच्चारणं क्रियते? वर्णानां। वर्ण को छोड़ के और किसी वस्तु का उच्चारण नहीं हो सकता, वर्णों का ही उच्चारण करते। घट बोले तो हमने घा आ टा आ ये 4 वर्णों का ही उच्चारण किया है। ठीक है। तस्मात् हलन्त्यम इति सूत्रस्य परिष्कृतः अर्थः वक्तव्यः। आद्योच्चारण विषयः अन्त्यः हल् इत्संज्ञः स्यात्। ठीक है। यथा आ इ उण सूत्रस्य णकारः आद्योच्चारण विषयः अपि अस्ति, अन्त्यः अपि अस्ति, पुनः हल् अपि अस्ति। आद्योच्चारण विषयः अपि भवेत्, अन्त्यः अपि भवेत्, पुनः हल् अपि भवेत्, तदा तस्य इत्संज्ञा भवति। हल् अस्ति किन्तु अन्त्यः नास्ति चेदपि इत्संज्ञा न भविष्यति। अन्त्यः अपि अस्ति, हल् अपि अस्ति, किन्तु आद्योच्चारण विषयः नास्ति चेदपि इत्संज्ञा न भविष्यति। आद्योच्चारण विषयः अपि अस्ति, हल् अपि अस्ति, किन्तु अन्त्यः नास्ति चेदपि इत्संज्ञा न भविष्यति। यः वर्णः आद्योच्चारण विषयः भवेत्, अन्त्यः भवेत्, पुनः हल् भवेत्, तस्यैव इत्संज्ञा भवति। तस्मात् हलन्त्यम् इति सूत्रेण यदा यत्र कुत्रापि यस्मिन् कस्मिंश्चित् प्रयोगे भवन्तः यदा इत्संज्ञां कुर्वन्ति तदा तत्र एतत् त्रयं द्रष्टव्यम्। आद्योच्चारण विषयः भवेत्, अन्त्यः भवेत्, पुनः हल् भवेत्। हलन्त्यम्। अधुना सूत्रमस्ति तदेव लिखितमस्ति। हलन्त्यम् उपदेशेन्त्यं हलित् स्यात् उपदेशः आद्योच्चारणम ततः अण अच इत्यादि संज्ञा सिद्ध हो। अभी अण अच सभी प्रत्याहार हमारे सिद्ध हो गए। चतुर्दश वर्णानाम इत संज्ञा संजाता एवं च चतुर्दश वर्णैः येषाम् येषां प्रत्याहाराणां सिद्धि भवति तेषां समेषाम् अपि प्रत्याहाराणां सिद्धिः संजाता। अधुना अच इत्यस्य कः अर्थः इति अस्माभिः वक्तुं शक्यते, अण् इत्यस्य कः अर्थः इति वक्तुं शक्यते, अल् इत्यस्य कः अर्थः, हल् इत्यस्य कः अर्थः, वल् इत्यस्य कः अर्थः, रल् इत्यस्य कः अर्थः इति अस्माभिः अधुना ज्ञातमस्ति, वयं वक्तुं शक्नुमः। तदा अपरं सूत्रम् आगच्छति। किमस्ति? अस्माभिः किमुक्तमस्ति? लण् मध्ये त्युत्संज्ञकः। लण् सूत्रे यः अकारः अस्ति सः अपि इत्संज्ञकः अस्ति, किन्तु सः अन्त्यः नास्ति, हल् नास्ति। अतः लण् सूत्रे यः अकारः अस्ति तस्य इत्संज्ञा हलन्त्यम् इति सूत्रेण तु न भविष्यति। अतः तस्य इत्संज्ञा केन सूत्रेण? तदा अचाम् इत्संज्ञा विधायकं सूत्रं वदति। उपदेशे
जनुनासिक इत्। किं सूत्रमस्ति? उपदेशे जनुनासिक इत्। उपदेशे जनुनासिक इत्। अस्मिन् सूत्रे कति पदानि सन्ति? तर्हि 4 पदानि सन्ति। उपदेशे इति सप्तम्यन्तं पदम्, अच् इति प्रथमान्तं पदम्, अनुनासिकः इति प्रथमान्तं पदं, पुनः इत् इति प्रथमान्तं पदम्। उपदेशे इति सप्तम्यन्तं पदम्, अच् इति प्रथमान्तं पदम्, अनुनासिकः इति प्रथमान्तं पदम्, इत् इति प्रथमान्तं पदम्, स्यात् इति क्रियापदस्य अध्याहारः क्रियते, एवं च सूत्रार्थः भवति उपदेशे अनुनासिकः अच् इत् संज्ञः स्यात्। उपदेशे अनुनासिकः अच् इत् संज्ञः स्यात्। अत्रापि उपदेशे इत्यस्य कः अर्थः? आद्योच्चारणे। तस्मात् वयं किं वदिष्यामः? आद्योच्चारणे अनुनासिकः अच् इत् संज्ञः स्यात्। आद्योच्चारणे इत्यस्यापि अर्थः आद्योच्चारण विषयः। तेन फलितार्थकथनमस्ति आद्योच्चारण विषयः। इदं वक्तव्यम्। आद्योच्चारण विषयः अनुनासिकः अच् इत् संज्ञः स्यात् इति सूत्रार्थः। अचः इत् संज्ञः भवति, इत् संज्ञा भवति, सः अच् कीदृशः भवेत्? अनुनासिकः भवेत् अथ च आद्योच्चारण विषयः भवेत्। कीदृशः भवेत्? अनुनासिकः भवेत् अथ च आद्योच्चारण विषयः भवेत्। यथा लण् इति सूत्रमस्ति। इदम् आद्योच्चारणम् अस्ति। लण् इत्यस्य यदुच्चारणं तद् आद्योच्चारणम् अस्ति। आद्योच्चारणस्य विषयः ला अस्ति, आ अस्ति, पुनः ण अस्ति। तो अत्र यः आ अस्ति, ला आ ण, अयं यः आ अस्ति सः आद्योच्चारण विषयः अस्ति न वा? पुनः अच् अस्ति न वा? अच् प्रत्याहारे आगच्छति। पुनः अयम् अनुनासिकः अपि अस्ति। किमस्ति? अनुनासिकः अस्ति। अनुनासिकः अस्ति इति कथं ज्ञायते? तर्हि आचार्याणां व्याख्यानस्य प्रामाण्यात् व्याख्याकर्तृभिः उक्तमस्ति अयम् अकारः अनुनासिकः अस्ति। तस्मात् लण् सूत्रस्य मध्ये यः आ अस्ति सः अच् अस्ति, अनुनासिकः अस्ति, पुनः आद्योच्चारण विषयः अस्ति। तर्हि आद्योच्चारण विषयः यः
अनुनासिकः अच् भवति सः अपि इत्संज्ञः भवति। एवं च अस्य अकारस्य उपदेशे जनुनासिक इत् इति सूत्रेण इत्संज्ञा भवति। ठीक है। तेन लण् इति सूत्रस्य अकारस्य संज्ञा संजाता। तेन किं सिद्धं? कारणम् अस्माकं सिद्धान्तः अस्ति या या संज्ञा सा सा फलवती। या या संज्ञा सा सा फलवती। या या संज्ञा सा सा फलवती इति सिद्धान्तः अस्ति। तर्हि यथा आ इ उण् इत्यस्मिन् सूत्रे णकारस्य संज्ञा संजाता, तर्हि किं फलं? तर्हि अण् प्रत्याहारस्य सिद्धि फलम्। णकारस्य संज्ञां विना अण् प्रत्याहारः न भवति। प्रत्याहारे अन्तिमः वर्णः इत् अपेक्षितः अस्ति। तर्हि यदि कश्चित् भवन्तं पृच्छति आ इ उण् इत्यत्र णकारस्य संज्ञा भवद्भिः कृता, तस्याः किं फलं? तर्हि वक्तव्यम् अण् प्रत्याहार सिद्धि फलम्। रि लृक् इत्यत्र ककारस्य संज्ञा संजाता, तस्याः किं फलं? तर्हि भवद्भिः वक्तव्यम् अक् प्रत्याहार सिद्धि फलम्, इक् प्रत्याहार सिद्धि फलम्। एओं अत्र ङकारस्य संज्ञा संजाता, तस्याः किं फलम्? एङ् प्रत्याहार सिद्धि फलम्। ऐ औच् इत्यत्र चकारस्य संज्ञा संजाता, तस्याः किं फलम्? अच् प्रत्याहार सिद्धि फलम्, एच् प्रत्याहार सिद्धि फलम्, इच् प्रत्याहार सिद्धि फलम्। हल् इति सूत्रस्य लकारस्य संज्ञा, तस्याः किं फलम्? तर्हि अल् प्रत्याहार सिद्धि, हल् प्रत्याहार सिद्धि, बल प्रत्याहार सिद्धि, झल प्रत्याहार सिद्धि, शल प्रत्याहार सिद्धि। तस्मात् इत संज्ञा वा भवेत्, अन्य कापि संज्ञा वा भवेत्। व्याकरणे यदि कस्यचित् वर्णस्य केनचित् सूत्रेण कापि संज्ञा यदि विहिता अस्ति, तर्हि तस्याः फलम् अवश्यं वक्तव्यं भवति। फलं नास्ति चेत् संज्ञा न भवति। निष्फला संज्ञा व्याकरणशास्त्रे न भवति। प्रयोजनं विना किमपि नोच्यते। अत्र व्याकरणस्य विषये, पाणिनीय व्याकरणस्य विषये भगवान् पतञ्जलिः वदति वर्णेन अपि अनर्थकेन न भवितव्यम्। एकः वर्णः अपि अनर्थकः नास्ति, एका मात्रा अपि अनर्थिका नास्ति। एका मात्रा अपि भगवता पाणिनिना योजिता अस्ति, तर्हि तस्याः अवश्यं किमपि फलम् अस्ति। फलं विना सः चिह्नमपि न दत्तवान् कुत्रापि। तस्मात् एकः अपि वर्णः अत्र अनर्थकः अस्ति इति केनापि वक्तुं न शक्यते। तस्मात् संज्ञा अस्ति तर्हि फलम् अवश्यं वक्तव्यम्। ह य व र ट लण्।
अत्र अकारस्य संज्ञा अस्ति, तस्याः फलं किम् अस्ति? र प्रत्याहार सिद्धिः। यथा अत्र इत अस्ति न वा? आ, तर्हि अन्त्ये इति पदेन अकारस्य ग्रहणं कृतम्, आदिपदेन रा इत्यस्य ग्रहणं कृतं, तो सम्मेलने सति किं भवति? रा। अयं रा रकारात् आरभ्य अकारपर्यन्तं मध्ये ये वर्णाः सन्ति तेषां संज्ञा। तर्हि रा आ अनयोर्मध्ये कः वर्णः अस्ति? रा ला। ला और पुनः आदि रा, तेन रा इत्यनेन रा ला इत्यनयोः बोधः भवति। ठीक है। लणसूत्रस्य अकारस्य संज्ञायाः फलं किमस्ति? रा प्रत्याहार सिद्धिः। अधुना अस्माभिः पठितमस्ति आदिवर्णात् आरभ्य अन्तवर्णं यावत् मध्ये ये वर्णाः सन्ति तेषां संज्ञा भवति। तर्हि यथा किम् अस्ति? आ इ उ ण रि लृ क, यथा अक् प्रत्याहारः अस्ति, तो मध्ये तु णकारः अपि अस्ति न वा? तर्हि अक् प्रत्याहारे णकारस्यापि ग्रहणं भवेत्, किन्तु तत्तु भवद्भिः न कृतं। तदा भट्टोजी दीक्षितः वदति प्रत्याहारेषु इतां न ग्रहणम्, प्रत्याहारेषु इतां न ग्रहणम्, प्रत्याहारेषु इत्संज्ञक वर्णानां ग्रहणं न कर्तव्यम्, प्रत्याहारेषु इत्संज्ञक वर्णानां ग्रहणं न कर्तव्यम् इति भट्टोजी दीक्षितः वदति। किं मानं? तर्हि आचार्याणां प्रयोगाः प्रमाणानि सन्ति, तद्वयं परं पठिष्यामः। तस्मात् यद्यपि णकारः मध्ये अस्ति किन्तु सः इत्संज्ञकः अस्ति, तस्मात् तस्य ग्रहणं न भवति। आ इ उण् इत्यत्र णकारः इत्संज्ञकः अस्ति, ऋ इत्यत्र ककारः इत्संज्ञकः अस्ति, एयोङ् इत्यत्र ङकारः इत्संज्ञकः अस्ति। इत्संज्ञकः यः वर्णः भवति तस्य प्रत्याहारे गणना न भवति। एवं स्थितिः अस्ति। अत्र अद्य एतावत्पर्यन्तमेव पठामः। भवन्तः किञ्चित् विचिन्त्य आगच्छन्तु, तेन इतः परं यदि किमपि चिन्तनं न कुर्वन्ति चेत् विषयः मनसि न तिष्ठति, तस्मात् किञ्चित्